श्रीगणेशाय नमः। श्रीबटुकभैरवस्तोत्रम्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रतः क्षत्रियो विराट् शमशानवासी मांसासी खर्परासी स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदः सिद्धसेवितः कंकालः कालशमनः कलाकाष्ठातनोकवी त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गल्लोचनः शूलपाणि खड्गपाणि कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकपः तनयोडिम्बः शान्तः शान्तजनप्रियः बड्गो बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीशखा भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मुंडी च नागयज्ञोपवीतकः जमृणो मोहनस्तंभि मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुग्नाथो बालो बालपराक्रमः नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुग्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधिः कान्तः कामिनी वशकृद्वशी सर्वसिद्धिप्रदो वैद्य प्रभु विष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः।